श्रीभगवानुवाच प्रजहाति यदा कामान्। श्रीभगवानुवाच प्रजहाति यदा कामान्। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः। स्थितप्रज्ञस्तदोच्यते स्थितप्रज्ञस्तदोच्यते स्थितप्रज्ञस्तदोच्यते। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। श्रीभगवानुवाच प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते।